श्री दत्त स्तोत्रम हे स्तोत्र दररोज 36 वेळा म्हणावे। या स्तोत्राच्या पठणाने जीवन संपूर्ण सुखी होते आणि श्री दत्तात्रेयांची कृपा होते। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन् शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं कन्थादो पञ्च आधारी कण्ठमालां च पादुकां कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्री दत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन् शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं कन्थादो पञ्च आधारी कण्ठमालां च पादुकां कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्री दत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन् शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं कन्थादो पञ्च आधारी कण्ठमालां च पादुकां कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्री दत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन् शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्। अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः। तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन्। शैलीशृङ्गी तथा मुद्रा दण्डपात्रजिनासनं। कन्थादो पञ्च आधारी कण्ठमालां च पादुकां। कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम्। दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा। स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः। मातापुरनिवासी च देवो दत्तात्रेयो मुनिः। नित्यस्नानं प्रकुरुते भागीरथ्यां दिने दिने। दत्तात्रेयो हरिः साक्षात् वसन्ते सह्यपर्वते। भक्तानां वरदो नित्यं सद्देवश्चिन्तितं मया। नागहारधरो देवो मुकुटादिसमन्विता। पुष्पमालाधरो देवो सद्देवो वरदो मम। अत्रिजो देवदेवेशो मातुर्लिङ्गधरप्रभु। सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा। श्रीदत्तस्तोत्रं सम्पूर्णम्।